शौनक उवाच हत्वा स्वरिक्थस्पृध आततायिनो युधिष्ठिरो धर्मभृताङ्गविस्थितः सहानुजैः प्रत्यवरुद्धभोजनः कथं प्रवृत्तः किमकार्षीत्ततः। सूत उवाच वंशं कुरोर्वंशदवाग्निनिर्हृतं संरोहयित्वा भवतापनो हरिः निवेशयित्वा निजराज्य ईश्वरो युधिष्ठिरं प्रीतमना बभूवः। याजयित्वाश्वमेधैस्तान् त्रिभिरुत्तमकल्पकैः तद्यशः पावनं दिक्षु शतमन्योरिवातनोत्। निशम्य भीष्मोक्तमथाच्युतोदितं प्रवृत्तिविज्ञानविधूतविभ्रमः शशासगामिन्द्र इवाजिताश्रयः प्रणिध्युपात्ता मनुजानुवर्तितः। कामं ववर्षपर्जन्यः सर्वकामदुघामही शिशिचुस्मव्रजङ्गावः पयसात्यूधसो मुदा। नद्यः समुद्रा गिरयः सवनस्पतिविरुधः फलन्त्योषधयः सर्वाः काममन्वर्तुतस्य वै। नाधयो व्याधयः क्लेशाः दैवभूतात्महेतवः अजातशत्रावभवन् जन्तूनां राज्ञिकर्हिचित्। उषित्वा हस्तिनपुरे मासान् कतिपयान् हरिः सुहृदान् च विशोकाय स्वसुश्च प्रियकाम्यया आमन्त्र्य चाभ्यनुज्ञातः परिष्वज्याभिवाद्यतम्। आरुरोहरथं कैश्चित् परिष्वक्तोऽभिवादितः सुभद्रा द्रौपदी कुन्ती विदुरोऽथ युधिष्ठिरः। गन्धारी धृतराष्ट्रश्च युयुत्सुर्गौतमो यमौ वृकोदरश्च धौम्यश्च स्त्रियो मत्स्यसुतादयः नसेहिरे विमुह्यन्तो विरहं शार्गधन्वनः। तत्सङ्गान्मुक्तदुःसङ्गो हातुन्नोत्सहते बुधः कीर्त्यमानं यशो यस्य सकृदाकर्ण्यरोचनम्। तस्याभ्यस्तधियः पार्थाः सहेरन्विरहं कथम् दर्शनस्पर्शनालापशयनासनभोजनैः सर्वे ते निमिषैरक्षैस्तमनुद्रुतचेतसः वीक्षन्तस्नेहसम्बन्धाद्विचेरुस्तत्र तत्रः न्यरुन्धन्नुद्गलद्बाष्पमौत्कण्ठ्याद्देवकीसुते निर्यात्यगारान्नाभद्रमिति स्याद्बान्धवस्त्रियः। मृदङ्गशङ्खभेर्यश्च वीणापणवगोमुखाः धुन्धुर्यानकघण्टाद्याः नेदुर्दुन्दुभयस्तथा प्रासादशिखरारूढाः कुरुनार्यो दिदृक्षवः ववृषुः कुसुमैः कृष्णे प्रेमव्रीडस्मिते क्षणाः। सितातपत्रं जग्राहमुक्ता दामविभूषितम् रत्नदण्डं गुडाकेशः प्रियः प्रियतमस्यः। उद्धवः सात्यकिश्चैव व्यजने परमाद्भुते विकीर्यमाणः कुसुमैरेजे मधुपतिः पथि। अश्रूयन्ताशिषः सत्यास्तत्र तत्र द्विजेरिताः नानुरूपानुरूपाश्च निर्गुणस्य गुणात्मनः। अन्योन्यमासीत् सञ्जल्प उत्तमश्लोकचेतसाम् कौरवेन्द्रपुरस्त्रीणां सर्वश्रुतिमनोहरः। स्त्रिय ऊचुः स वै किलायं पुरुषः पुरातनो य एक आसीदविशेष आत्मनि अग्रे गुणेभ्यो जगदात्मनीश्वरे निमीलितात्मा निशिसुप्तशक्तिषु। स एव भूयो निजवीर्यचोदितां स्वजीवमायां प्रकृतिं सिसृक्षतीम् अनामरूपात्मनि रूपनामनि विधित्समानोऽनुससारशास्तिकृत्। स वा अयं यत्पदमत्र सूरयो जितेन्द्रिया निर्जितमातरिष्वनः पश्यन्ति भक्त्युत्कलितामलात्मना न त्वेषसत्त्वं परिमार्ष्टुमर्हति। स वा अयं सख्यनुगीतसत्कथो वेदेषु गुह्येषु च वेदवादिभिः य एक ईशो जगदात्मलीलया सृजत्यवत्यत्ति न तत्र सज्जते। यदा ह्यधर्मेण तमोऽधिका नृपा जीवन्ति तत्रैष हि सात्वतः किल। धर्मं भगं सत्यमृतं दयां यशो भवाय रूपाणि दधद्युगे युगे
अहो अलं श्लाघ्यतमं यदोः कुलं त्वहो अलं पुण्यतमं मधोर्वनम् यदेष पुंसां वृषभः प्रियश्रवा स्वजन्मना चङ्क्रमणेन चाञ्चति अहो बत स्वर्यशसस्तिरस्करी कुशस्थली पुण्ययशस्करी भुवः पश्यन्ति नित्यं यदनुग्रहेक्षितस्मितावलोकं स्वपतिं स्मयत्प्रजाः नूनं व्रतस्नानहुता दिनेश्वरः समर्चितो ह्यस्य गृहीतपाणिभिः पिबन्ति याः सख्यधरामृतं मुहुर्व्रजस्त्रियः सम्मुमुहुर्यदाशया या वीर्यशुल्केन हृता स्वयंवरे प्रमथ्य चैद्यप्रमुखान् विशुष्मिणः प्रद्युम्नसाम्बप्रमुखात्मजाः परा याश्च हृता भौमवधे सहस्रशः एताः पुरा स्त्रीत्वमवाप्तये समन्दिरस्तशोकं बत साधु कुर्वते यासां गृहात् पुष्करलोचनः पतिः न जात्वपैत्याकृतिभिर्हृदि स्पृशन् सूत उवाच एवं विधा गदन्तीनां स गिरः पुण्ययोषिताम् निरीक्षणेनाभिनन्दन् सस्मितेन ययौ हरिः अजातशत्रुः पृतनाङ्गोऽपीथाय मधुद्विषः परेभ्यः शङ्कितस्नेहात् प्रायुङ्क्तचतुरङ्गिणीम् अथ दूरागतान् शौरिः कौरवान् विदुरान्वितान् सन्निवर्त्य दृढं स्निग्धान् प्रायात् स्वनगरीं प्रियैः कुरुजाङ्गलपाञ्चालान् शूरसेनान् सयामुनान् ब्रह्मावर्तं कुरुक्षेत्रं मत्स्यान् सारस्वतानथ मरुधन्वमतिक्रम्य सौवीराभीरसैन्धवान् आनर्तान् भार्गवोपागाच्छ्रान्तवाहो मनाग्विभुः तत्र तत्र च तत्रत्यैर्हरिः प्रत्युद्यतार्हणः सायं भेजे दिशं पश्चाद्गविष्ठो गाङ्गतस्तदा आनर्तान् स उपव्रज्य स्वृद्धान् जनपदान् स्वकान् दद्मौ तेषां विषादं शमयन्निव स उच्चकाशे धवलोदरोदरोऽप्युरुक्रमस्याधरशोणशोणिमा दाध्मायमानः करकञ्जसम्पुटे यथाब्जषण्डे कलहंस उत्स्वनः तमुपश्रुत्य निनदन् जगद्भवभयापहम् प्रत्युद्ययुः प्रजाः सर्वा भर्तुर्दर्शनलालसाः नत्वोपनीतबलयोरवेर्दीपमिवादृताः आत्मारामं पूर्णकामन्निजलाभेन नित्यदा प्रीत्युत्फुल्लमुखाः प्रोचुर्हर्षगद्गदया गिरा पितरं सर्वसुहृदमवितारमिवार्भकाः नतास्महे नाथ सदाङ्घ्रिपङ्कजं विरिञ्च वैरिञ्च सुरेन्द्रवन्दितम् परायणं क्षेममिहेच्छतां परन्न यत्र कालः प्रभवेत्परप्रभुः भवायनस्त्वं भव विश्वभावनत्वमेव मातात्मसुहृत्पितापतिः त्वं सद्गुरुर्नः परमं च दैवतं यस्यानुवृत्त्या कृतिनो बभूविम अहो सनाथा भवता स्म यत्त्वयन्त्रैविष्टपानामपि दूरदर्शनम् प्रेमस्मितस्निग्धनिरीक्षणाननं पश्येम रूपं तव सर्वसौभगम् यर्ह्यम्बुजाक्षाञ्चति माधवो भवान् कुरून्मधून्वाथ सुहृद्दिदृक्षया तत्राब्दकोटिप्रतिमः क्षणो भवेद्रविं विनाक्ष्णामिव नस्तवाच्युत इति चोदीरिता वाचः प्रजानां भक्तवत्सलः शृण्वानोऽनुग्रहं दृष्ट्या वितन्वन् प्राविशत्पुरीम् मधुभोजदशार्हार्हकुकुरान्धकवृष्णिभिः आत्मतुल्यबलैर्गुप्तान्नागैर्भोगवतीमिव सर्वर्तु सर्वविभवैः पुण्यवृक्षलताश्रमैः उद्यानोपवनारामैर्धृतपद्माकरश्रियम् गोपुरद्वारमार्गेषु कृतकौतुकतोरणाम् चित्रध्वजपताकाग्रैरन्तः प्रतिहतातपाम् सम्मार्जितमहामार्गरथ्यापणकचत्वराम् सिक्ताङ्गन्धजलैरुप्तां फलपुष्पाक्षताङ्कुरैः द्वारिद्वारिगृहाणां च दध्यक्षतफलेक्षुभिः
अलङ्कृतां पूर्णकुम्भैर्बलिभिर्धूपदीपकैः निशम्य कृष्णमायान्तं वसुदेवो महामनाः अक्रूरश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः प्रद्युम्नाश्चारुदेष्णश्च साम्बो जाम्बवती सुतः प्रहर्षवेगोच्छ्वसितशयनासनभोजनाः वारणेन्द्रं पुरस्कृत्य ब्राह्मणैः ससुमङ्गलैः शङ्खतूर्यनिनादेन ब्रह्मघोषेण चादृताः प्रत्युज्जग्मूरथैर्हृष्टाः प्रणयागतसाध्वसाः वारमुख्याश्च शतशो यानैस्तद्दर्शनोत्सुकाः चलत्कुण्डलनिर्भातकपोलवदनश्रियः नटनर्तकगन्धर्वाः सूतमागधबन्दिनः गायन्ति चोत्तमश्लोकचरितान्यद्भुतानि च भगवांस्तत्र बन्धूनां पौराणामनुवर्तिनां यथा विद्युपसङ्गम्य सर्वेषां मानमादधे प्रह्वाभिवन्दनाश्लेषकरस्पर्शस्मिते क्षणैः आश्वस्य आश्वपाकेभ्यः वरैश्चाभिमतैर्विभुः स्वयं च गुरुभिर्विप्रैः सदारैस्थविरैरपि आशीर्भिर्युज्यमानोऽन्यैर्बन्धुभिश्चाविशत्पुरम् राजमार्गं गते कृष्णे द्वारकायाः कुलस्त्रियः हर्म्याण्यारुरुहुर्विप्रास्तदीक्षणमहोत्सवाः नित्यं निरीक्षमाणानां यद्यपि द्वारकौकसां न वितृप्यन्ति हि दृशः श्रियो धामाङ्गमच्युतम् श्रियो निवासो यस्योरः पानपात्रं मुखं दृशां बाहवो लोकापालानां सारङ्गाणां पदाम्बुजम् सितातपत्रव्यजनैरुपस्कृतः प्रसूनवर्षैरभिवर्षितः पथि पिशङ्गवासावनमालया बभौ घनो यथार्कोडुपचापवैद्युतैः प्रविष्टस्तु गृहं पित्रोः परिष्वक्तः स्वमातृभिः ववन्दे शिरसा सप्तदेवकी प्रमुखा मुदा ताः पुत्रमङ्कमारोप्य स्नेहश्रुतपयोधराः हर्षविह्वलितात्मानः शिशिचुर्नेत्रजैर्जलैः यथा विशत्स्वभवनं सर्वकाममनुत्तमम् प्रासादायत्र पत्नीनां सहस्राणि च षोडश शतमष्टोत्तरं चैव वज्रवैडूर्यमण्डिताः पत्न्यः पतिं प्रोष्य गृहानुपागतं विलोक्य सञ्जातमनो महोत्सवाः तस्थुरारात् सहसा सनाश्रयाः साकम्पितव्रीडितलोचनाननाः तमात्मजैर्दृष्टिभिरन्तरात्मना दुरन्तभावाः परिरेभिरे पतिं निरुद्धमप्यस्रवदम्बुनेत्रयोः विलज्जतीनां भृगुवर्यवैक्लवात् यद्यप्यसौ पार्श्वगतो रहो गतस्तासां तथाप्यङ्घ्रियुगन्नवन्नवम् पदे पदे काविरमेत तत्पदाच्चलापि यं शीर्णजहाति कर्हिचित् एवं नृपाणां क्षितिभारजन्मनामक्षौहिणीभिः परिवृत्ततेजसां विधाय वैरं श्वसनो यथानलं मिथो वधेनोपरतो निरायुधः स एष नरलोकेऽस्मिन्नवतीर्णः स्वमायया रेमे स्त्रीरत्नकूटस्थो भगवान् प्राकृतो यथा उद्दामभावपिशुनामलवल्गुहासव्रीडावलोकविहतो मदनोऽपि यासां सम्मुह्य चापमजहात् प्रमदोत्तमास्ता यस्येन्द्रियं विमथितुं कुहकैर्न शेकुः मन्यते तन्मयं लोको ह्यसङ्गमपि सङ्गिनम् आत्मौपं येन मनुजं प्रावृण्वानमतो बुधः यत्तदीशनमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मस्थैर्यथा बुद्धिस्तदाश्रया तं मे निरेखला मूढास्त्रैणं चानुव्रतं हरेः अप्रमाणविदो भर्तुरीश्वरं मतयो यथा शौनक उवाच अश्वत्थाम्ना विसृष्टेन ब्रह्मशीर्ष्णोरुतेजसा उत्तराया हतो गर्भ ईशेनोज्जीवितः पुनः
तस्य जन्म महाबुद्धेः कर्माणि च गृणीहिनः निधनं च यथैवासीत् स प्रेत्य गतवान् यथा तदिदं श्रोतुमिच्छामि वक्तुं वा यदि मन्यसे ब्रूहि नः श्रद्दधानानां यस्य ज्ञानमदाच्छुकः। सूत उवाच अपीपलद्धर्मराजः पितृवद्रञ्जयन् प्रजाः निःस्पृहः सर्वकामेभ्यः कृष्णपादानुसेवया सम्पदः क्रतवो विप्रा महिषी भ्रातरो मही जम्बुद्वीपाधिपत्यं च यशश्च त्रिदिवङ्गतम् किन्ते कामातुरस्यार्था मुकुन्दमनसो द्विजाः नाधिजह्रुर्मुदं राज्ञः क्षुधितस्य यथेतरे मातुर्गर्भगतो वीरः स तदा भृगुनन्दन ददर्श पुरुषं कञ्चिद्दह्यमानोऽस्त्रतेजसा अङ्गुष्ठमात्रममलं स्फुरत्पुरटमौलिनम् आपीच्य दर्शनं श्यामं तटिद्वाससमच्युतम् श्रीमद्दीर्घचतुर्बाहुं तप्तकाञ्चनकुण्डलम् क्षतजाक्षं गदापाणिमात्मनः सर्वतो दिशम् परिभ्रमन्तमुल्काभां भ्रामयन्तं गदां मुहुः अस्त्रतेजस्वगदया नीहारमिव गोपतिः विधमन्तं सन्निकर्षे पर्यैक्षतकैत्यसौ विधूय तदमेयात्मा भगवान् धर्मगुग्विभुः मिषतो दशमास्यस्य तत्रैवान्तर्दधे हरिः ततः सर्वगुणोदर्के सानुकूलग्रहोदये जज्ञे वंशधरः पाण्डोर्भूयः पाण्डुरिवौजसा तस्य प्रेतमना राजा विप्रैर्धौम्यकृपादिभिः जातकं कारयामास वाचयित्वा च मङ्गलम् हिरण्यङ्गां महीं ग्रामान् हस्त्यश्वान् नृपतिर्वरान् प्रादात्स्वन्नं च विप्रेभ्यः प्रजातीर्थे सतीर्थवित् तमूचुर्ब्राह्मणास्तुष्टा राजानं प्रश्रयानतम् एष ह्यस्मिन् प्रजातन्तौ कुरूणां पौरवर्षभ दैवेन प्रतिघातेन कुले संस्थामुपेयुषी रातो वोऽनुग्रहार्थाय विष्णुना प्रभविष्णुना तस्मान्नाम्ना विष्णुरात इति लोके बृहच्छ्रवाः भविष्यति न सन्देहो महाभागवतो महान्। राजोवाच अप्येष वंश्यान् राजर्षीन् पुण्यश्लोकान् महात्मनः अनुवर्तितास्विद्यशसा साधुवादेन सत्तमाः। ब्राह्मणा ऊचुः पार्थप्रजाविता साक्षादिक्ष्वाकुरिव मानवः ब्रह्मण्यः सत्यसन्धश्च रामो दाशरथिर्यथा एष धाता शरण्यश्च यथा ह्यौषी नरः शिबिः यशो वितनिता स्वानान् दौशन्तिरिव यज्वनाम् धन्विनामग्रणीरेष तुल्यश्चार्जुनयोर्द्वयोः हुताश इव दुर्धर्षः समुद्र इव दुस्तरः मृगेन्द्र इव विक्रान्तो निषेव्यो हिमवानिव तितिक्षुर्वसुधेवासौ सहिष्णुः पितराविव पितामहसमः साम्ये प्रसादे गिरिशोपमः आश्रयः सर्वभूतानां यथा देवो रमाश्रयः सर्वसद्गुणमाहात्म्य एष कृष्णमनुव्रतः रन्तिदेव इवोदारो ययातिरिव धार्मिकः धृत्यां बलिसमः कृष्णे प्रह्लाद इव सद्ग्रहः आहर्तैषोऽश्वमेधानां वृद्धानां पर्युपासकः राजर्षीणां जनयिता शास्ता चोत्पथगामिनां निग्रहीता कलेरेष भुवो धर्मस्य कारणात् तक्षकादात्मनो मृत्युं द्विजपुत्रोपसर्जितात् प्रपत्स्यत उपश्रुत्य मुक्तसङ्गः पदं हरेः जिज्ञासितात्मयाथात्म्यो मुनेर्व्याससुतादसौ हित्वेदं नृपगङ्गायां यास्यत्यद्धा कुतो भयम्
इति राज्ञ उपादिश्य विप्रा जातककोविदाः लब्धापचितयः सर्वे प्रतिजग्मुस्वकान् गृहान्। स एष लोके विख्यातः परीक्षिदिति यः प्रभुः सर्पदष्टिमनुध्यायन् परीक्षेत नरेष्विह। स राजपुत्रो ववृध आशु शुक्ल इवोडुपः आपूर्यमाणः पितृभिः काष्ठाभिरिव सोन्वहम् यक्ष्यमाणोऽश्वमेधेन ज्ञातिद्रोहजिहासया राजा लब्धधनो दध्यावन्यत्र करदण्डयोः तदभिप्रेतमालक्ष्य भ्रातरोच्युतनोदिताः धनं प्रहीणमाजह्रुरुदीच्या भूरिशो दिशः तेन संभृतसंभारो लब्धकामो युधिष्ठिरः वाजिमेधैस्त्रिभिराजा यज्ञेशमयजद्धरिम् आहूतो भगवान् राज्ञा याजयित्वा द्विजैर्नृपम् उवास कतिचिन्मासान् सुहृदः प्रियकाम्यया ततो राज्ञाभ्यनुज्ञातः कृष्णया सह बन्धुभिः ययौ द्वारवतीं ब्रह्मन् सार्जुनो यदुभिर्वृतः। सूत उवाच विदुरस्तीर्थयात्रायां मैत्रेयादात्मनो गतिम् ज्ञात्वा गाद्धस्तिनपुरन्तया वाप्तविवित्सितः यावतः कृतवान् प्रश्नान् क्षत्ता कौशारवाग्रतः जातैकभक्तिर्गोविन्दे तेभ्यश्चोपररामः तं बन्धुमागतं दृष्ट्वा धर्मपुत्रः सहानुजः धृतराष्ट्रो युत्सुश्च सूतः शारद्वतः पृथा गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी अन्याश्च जामयः पाण्डोर्ज्ञातयः ससुतास्त्रियः प्रत्युज्जग्मुः प्रहर्षेण प्राणांस्तन्व इवागतान् अभिसङ्गम्य विधिवत्परिष्वङ्गाभिवन्दनैः मुमुचुः प्रेमबाष्पौघं मिथ औत्कण्ठ्यकातराः राजा तमर्हयाञ्चक्रे कृतासनपरिग्रहम् तं भुक्तवन्तमासीनं विश्रान्तं सुखमासने प्रश्रयावनतो राजा प्राहस्वानाञ्च शृण्वताम्। युधिष्ठिर उवाच अपि स्मरथनो युष्मत्पक्षच्छायासमेधितान् विपद्गणाद्विषाज्ञादेर्मोचिता यत्समातृकाः कया वृत्त्या वर्तितं वैचरद्भिः क्षितिमण्डलम् तीर्थानि क्षेत्रमुख्यानि सेवितानीह भूतले भवद्विधा भागवतास्तीर्थभूता स्वयं प्रभो तीर्थीकुर्वन्ति तीर्थानि स्वात्मस्थेन गदाभृता अपि नः सुहृदस्तात बान्धवाः कृष्णदैवताः दृष्टाः श्रुता वा यदवस्वपुर्यां सुखमासते इत्युक्तो धर्मराजेन सर्वं तत्समवर्णयत् यथानुभूतं भ्रमता विना यदुकुलक्षयम् तत्त्वप्रियं दुर्विषयं नृणां स्वयमुपस्थितं नावेदयत्सुकर्णो दुःखितान् द्रष्टुमक्षमः कञ्चित्कालमथावाच्सीत् सत्कृतो देववत्स्वकैः भ्रातुर्ज्येष्ठस्य श्रेयस्कृत्सर्वेषां प्रीतिमावहन् अबिभ्रदर्यमाद्दण्डं यथा घमघकारिषु यावद्बभारशूद्रत्वं शापाद्वर्षशतं यमः युधिष्ठिरो लब्धराज्यो दृष्ट्वा पौत्रं कुलन्धरम् भ्रातृभिर्लोकपालाभैर्मुमुदे परया श्रिया अथामन्त्र्याच्युतो बन्धून् निवर्त्यानुगतान् विभुः अर्जुनोद्धवशैनेयैर्ययौ द्वारवतीं हयैः एवं गृहेषु सक्तानां प्रमत्तानां गृहे हया अत्यक्रामदविज्ञातः कालः परमदुस्तरः विदुरस्तदभिप्रेत्य धृतराष्ट्रमभाषत राजन्निर्गम्यतां शीघ्रं पश्येदं भयमागतम् प्रतिक्रिया न यस्येह कुतश्चित् कर्हिचित् प्रभो स एष भगवान् कालः सर्वेषां नः समागतः
येन चेहाभिपन्नोऽयं प्राणैः प्रियतमैरपि जनः सद्यो वियुज्येत किमुतान्यैर्धनादिभिः पितृभ्रातृसुहृत्पुत्रा हतास्ते विगतं वयः आत्मा च जरया ग्रस्तः परगेहमुपाससे अहो महीयसी जन्तोर्जीविताशायया भवान् भीमापवर्जितं पिण्डमादत्से गृहपालवत् अग्निर्निसृष्टो दत्तश्च गरोदाराश्च दूषिताः हृतं क्षेत्रं धनं येषां तदन्नैरसुभिः कियत् तस्यापि तव देहोऽयं कृपणस्य जिजीविषोः परेत्यनिच्छतो जीर्णो जरया वाससी इव गतस्वार्थमिमं देहं वियुक्तो मुक्तबन्धनः अविज्ञातगतिर्जह्यात् स वै धीर उदाहृतः यस्वतः परतो वेहजातनिर्वेद आत्मवान् हृदि कृत्वा हरिङ्गेहात् प्रव्रजेत् स नरोत्तमः अथोजीचीन्दिशं यातु स्वैरज्ञातगतिर्भवान् इतोर्वाक्प्रायशः कालः पुंसां गुणविकर्षणः एवं राजा विदुरेणानुजेन प्रज्ञाचक्षुर्बोधित आजमीढः छित्त्वा स्वेषु स्नेहपाशान् दृढिम्नो निश्चक्राम भ्रातृसन्दर्शिताध्वा पतिं प्रयान्तं सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी हिमालयन्यस्तदण्डप्रहर्षं मनस्विनामवसत्संविहारम् अजातशत्रुः कृतमैन्त्रो हुताग्निर्विप्रान्नत्वातिलगो वस्त्ररुग्मैः गृहान् प्रविष्टो गुरुवन्दनाय न चापश्यत्पितरौ सौबलीं च तत्र सञ्जयमासीनं पप्रच्छोद्विग्नमानसः गावद्गणे क्वनस्तातो वृद्धो हीनश्च नेत्रयोः अम्बावाहतपुत्रार्ता पितृव्यः क्वगतः सुहृत् अपि मय्यकृतप्रज्ञे हतबन्धुस्वभार्यया आशंसमानः शमलं गङ्गायान् दुःखितोपतत् पितर्युपरते पाण्डौ सर्वान्नः सुहृदः शिशून् अरक्षतां व्यसनतः पितृव्यौ क्वगतावितः सूत उवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मेश्वरमचक्षाणो न प्रत्याहाति पीडितः विसृज्याश्रूणिपाणिभ्यां विष्टभ्यात्मानमात्मना अजातशत्रुं प्रत्यूचे प्रभोः पादावनुस्मरन् सञ्जय उवाच अहं च व्यंसितो राजन् पित्रोर्वः कुलनन्दन न वेदसाध्व्या गान्धार्या मुषितोऽस्मि महात्मभिः सूत उवाच एतस्मिन्नन्तरे विप्रा नारदः प्रत्यदृश्यत वीणान् त्रितन्त्रीन् ध्वनयन् भगवान् सह तुम्बुरुः राज्ञादरोपनीतार्घ्यं प्रत्युत्थानाभिवन्दितम् परमासन आसीनं कौरवेन्द्रोऽभ्यभाषत युधिष्ठिर उवाच नाहं वेदगतिं पित्रोर्भगवान् क्वगतावितः कर्णधार इवापारे सीदतां पारदर्शनः नारद उवाच मा कञ्चन शुचो राजन्यदीश्वरवशं जगत् स संयुनक्ति भूतानि स एव वियुनक्ति च यथा गावो नसि प्रोतास्तन्त्यां बद्धाः स्वदामभिः वाक्तन्त्यान्नामभिर्बद्धा वहन्ति बलिमीशितुः यथा क्रीडोपस्कराणां संयोगविगमाविह इच्छया क्रीडितुः स्यातान् तथैवेषेच्छया नृणाम् यन्मन्यसे ध्रुवं लोकमध्रुवं चाथवो भयम् सर्वथा हि न शोच्यास्ते स्नेहादन्यत्र मोहजात् तस्माज्जह्यङ्गवैक्लव्यमज्ञानकृतमात्मनः कथं त्वनाथाः कृपणावर्तेरन् बत मामृते कालकर्मगुणाधीनो देहोऽयं पाञ्चभौतिकः कथमन्यांस्तु गोपायेत् सर्पग्रस्तो यथा परम्
अहस्तानि सहस्तानाम् अपदो द्विचतुष्पदाम् अणूनितातमहतान् जीवो जीवस्य जीवनम् तदिदं भगवान् राजन्नेक आत्मात्मनां स्वदृक् अन्तरोऽनन्तरो भाति पश्य त्वं माययोरुताम् सोऽयमद्य महाराज भगवान् भूतभावनः कालरूपोऽवतीर्णोऽस्याम् अभावाय सुरद्विषाम् निष्पादितं देवकृत्यमवशेषं प्रतीक्षते तावद्यूयमवेक्षध्वं भवेद्यावदिहेश्वरः धृतराष्ट्रः सह भ्रात्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवताऋषीणामाश्रमं गतः स्रोतोभिः सप्तभिर्यत्र स्वर्धुनी सप्तधाभ्यगात् सप्तानां प्रीतये नाम्ना सप्तस्रोतः प्रचक्षते स्नात्वा त्रिषवणं तस्मिन् हुत्वा चाग्नीन्यथाविधि अभ्भक्ष उपशान्तात्मा स आस्ते विगते क्षणः जितासनो जितश्वासः प्रत्याहृतषडिन्द्रियः हरिभावनया ध्वस्तरजः सत्त्वतमोमलः विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्यतम् ब्रह्मण्यात्मानमाधारे घटाम्बरमिवाम्बरे ध्वस्तमाया गुणोद्रेको निरुद्धकरणाशयः निवर्तिताखिलाहार आस्ते स्थाणुरिवाधुना तस्यान्तरायो नैवाभूत् सन्न्यस्ताखिलकर्मणः स वा अद्यतनाद्रजा परतः पञ्चमेहनी कलेवरं हास्यति हतच्च भस्मी भविष्यति दह्यमानेऽग्निभिर्देहे पत्युः पत्नी सहोटजे बहिः स्थित्वा पतिं साध्वी तमग्निमनुवेक्ष्यति विदुरस्तु तदाश्चर्यन्निशाम्य कुरु नन्दन हर्षशोकयुतस्तस्माद्गन्ता तीर्थनिषेवकः इत्युक्त्वा थारुहत्स्वर्गं नारदः सह तुम्बुरुः युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहाच्छुचः सूत उवाच सम्प्रस्थिते द्वारकायां जिष्णौ बन्धुदिदृक्षया ज्ञातुं माया मनुष्यस्य वासुदेवस्य चेहितम् व्यतीताः कतिचिन्मासास्तदा तु शतशो नृपः ददर्श घोररूपाणि निमित्तानि भृगूद्वः कालस्य च गतिं रौद्रां विपर्यस्तर्तु धर्मिणः पापीयसीनृणां वार्तां क्रोधलोभानृतात्मनां जिह्मप्रायं व्यवहृतं साध्यमिश्रं च सौहृदम् पितृमातृसुहृद्भ्रातृदम्पतीनां च कल्किताम् निमित्तान्यप्यरिष्टानि काले त्वनुगते नृणाम् लोभाद्यधर्मप्रकृतिं दृष्ट्वोवाचानुजन् नृपः युधिष्ठिर उवाच सम्प्रेषिते द्वारकायां जिष्णौ बन्धुदिदृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितम् गताः सप्ताधुना मासा भीमसेन तवानुजः नायाति कस्य वा हेतोर्नाहं वेदेदमञ्जसा अपि देवर्षिणादिष्टः सकालः प्रत्युपस्थितः यदात्मनोऽङ्गमाक्रीडं भगवानुत्सिसृक्षति येषान्नः सम्पदो राज्यन्दाराः प्राणाः कुलं प्रजाः आसंसपत्नविजयो लोकाश्च यदनुग्रहात् पश्योत्पातान्नरव्याघ्रभौमान् दिव्यान् सदैहिकान् घोरमाशंसतो दूराद्भयन्नो बुद्धिमोहनम् ऊर्वक्षिबाहवो मह्यं स्फुरन्त्यङ्गपुनः पुनः वेपथुश्चापि हृदये आराद्दास्यन्ति विप्रियम् शिवैषोद्यन्तमरुणमभिरौत्यनलानना मामङ्गसारमेयोऽयमभिधावत्यभीतवत् शस्ताः कुर्वन्ति मां सव्यं दक्षिणं पशवोपरे वाहांश्च पुरुषव्याघ्रलक्षये रुदतो मम
मृत्युदूतः कपोतोऽग्नावुलूकः कम्पयन्मनः प्रत्युलूकश्च हुङ्कारैरनिद्रौ शून्यमिच्छतः धूम्रादिशः परिधयः कम्पते कुस्सहाद्रिभिः निर्घातश्च महांस्तातसाकञ्च स्तनयित्नुभिः वायुर्वातिखरस्पर्शो रजसा विसृजं स्तमः असृग्वर्षन्ति जलदा बीभत्समिव सर्वतः सूर्यं हतप्रभं पश्य ग्रहमर्दं मिथो दिवि ससङ्कुले तु भगणे ज्वलिते इव रोदसी नद्यो नदाश्च क्षुभिताः सरांसि च मनांसि च न ज्वलत्यग्निराज्येन कालोऽयं किं विधास्यति न पिबन्ति स्तनं वत्सा न दुह्यन्ति च मातरः रुदन्त्यश्रुमुखा गावो न हृष्यन्तृषभा व्रजे दैवतानि रुदन्तीव स्विद्यन्ति ह्युच्चलन्ति च इमे जनपदा ग्रामाः पुरोद्यानाकराश्रमाः भ्रष्टश्रियो निरानन्दाः किमघं दर्शयन्ति नः मन्य एतैर्महोत्पातैर्नूनं भगवतः पदैः अनन्यपुरुषस्त्रीभिर्हीना भूर्हतसौभगा इति चिन्तयतस्तस्य दृष्टारिष्टेन चेतसा राज्ञः प्रत्यागमद्ब्रह्मण्यदुपुर्याः कपिध्वजः तं पादयोर्निपतितमयथा पूर्वमातुरम् अधोवदनमब्बिन्दून्मुञ्चन्तन्नयनाब्जयोः विलोक्योद्विग्नहृदयो विच्छाय मनुजन् नृप पृच्छति स्म सुहृन्मध्ये संस्मरन्नारदेरितम् युधिष्ठिर उवाच कच्चिदानर्तपुर्यान्न स्वजनाः सुखमासते मधुभोजदशार्हार्हसात्वतान्धकवृष्णयः शूरो मातामहः कच्चित् स्वस्त्यास्ते चाथमारिषः मातुलः सानुजः कच्चित् कुशल्यानकदुन्दुभिः सप्तस्वसारस्तत्पत्न्यो मातुलान्याः सहात्मजाः आसते सस्नुषा क्षेमं देवकी प्रमुखा स्त्रियः कच्चिद्राजाहुको जीवत्यसत्पुत्रोऽस्य चानुजः हृदीकः ससुतो क्रूरो जयन्तगदसारणाः आसते कुशलं कच्चिद्ये च शत्रुजिदादयः कच्चिदास्ते सुखं रामो भगवान् सात्वतां पतिः प्रद्युम्नः सर्ववृष्णीनां सुखमास्ते महारथः गम्भीररयो निरुद्धो वर्तते भगवानुत सुषेणश्चारुदेष्णश्च साम्बो जाम्बवती सुतः अन्ये च कार्ष्णिप्रवराः सपुत्रा ऋषभादयः तथैवानुचराः शौरेः श्रुतसेनोद्धवादयः सुनन्दनन्दशीर्षण्या ये चान्ये सात्वतर्षभाः अपि स्वस्त्यासते सर्वे रामकृष्णभुजाश्रयाः अपि स्मरन्ति कुशलमस्माकं बद्धसौहृदाः भगवानपि गोविन्दो ब्रह्मण्यो भक्तवत्सलः कच्चित्पुरे सुधर्मायां सुखमास्ते सुहृद्वृतः मङ्गलाय च लोकानां क्षेमाय च भवाय च आस्ते यदुकुलाम्भोधावाद्योऽनन्तसखः पुमान् यद्बाहुदण्डैर्गुप्तायां स्वपुर्यां यदवोर्चिताः क्रीडन्ति परमानन्दं महापौरुषिका इव यत्पादशुश्रूषणमुख्यकर्मणा सत्यादयो द्व्यष्टसहस्रयोषितः निर्जित्य सङ्ख्ये त्रिदशांस्तदाशिषो हरन्ति वज्रायुधवल्लभोचिताः यद्बाहुदण्डाभ्युदयानुजीविनो यदुप्रवीराह्यकुतो भयामुहुः अधिक्रमन्त्यङ्घ्रिभिराहतां बलात्सभां सुधर्मां सुरसत्तमोचिताम् कच्चित्ते नामयन्तातभ्रष्टतेजा विभासि मे अलब्धमानोऽवज्ञातः किं वा तातचिरोषितः कच्चिन्नाभियतो भावैः शब्दादिभिरमङ्गलैः न दत्तं युक्तमर्थिभ्य आशया यत्प्रतिश्रुतम्
कच्चित्त्वं ब्राह्यणं बालङ्गां वृद्धं रोगिणं स्त्रियं शरण्योपसृतं सत्त्वन्नात्याक्षीः शरणप्रदः कच्चित्त्वन्नागमो गम्यां वा सत्कृतां स्त्रियं पराजितो वाथ भवान्नोत्तमैर्नाधमैः पथि अपि स्वित्पर्यभुङ्क्तास्त्वं सम्भोज्या वृद्धबालकान् जुगुप्सितं कर्म किञ्चित् कृतवानसदक्षमम् कच्चित्प्रेष्ठतमेनाथ हृदयेनात्मबन्धुना शून्योऽसि रहितो नित्यं मन्यसे तेऽन्यथा हि ऋक् सूत उवाच एवं कृष्णसखः कृष्णो भ्रात्रा राज्ञा विकल्पितः नानाशङ्कास्पदं रूपं कृष्णविश्लेषकर्षितः शोकाग्निशुष्यद्वदनः हृत्सरोजं हतप्रभम् विभुन्तमेवानुध्यायन्नाशक्नोत् प्रतिभाषितुम् कृच्छ्रेण संस्तभ्य शुचः पाणिना मृज्यनेत्रजम् पारोक्ष्येण समुन्नद्धप्रणयौत्कण्ठ्यकातरः सख्यं मैत्रीं सौहृदं च सारथ्यादिषु संस्मरन् नृपमग्रजमित्याह बाष्पगद्गदया गिरा अर्जुन उवाच वञ्चितोऽहं महाराज हरिणा बन्धुरूपिणा येन मे पहृतं तेजो देवविस्मापनं महत् यस्य क्षणवियोगेन लोको ह्यप्रियदर्शनः उक्थेन रहितो ह्येष मृतकः प्रोच्यते यथा यत्संशयाद्रुपदगेह उपागतानां राज्ञां स्वयंवरमुखे स्मरदुर्मदानां तेजोहृतं खलु मया विहतश्च मत्स्यः सज्जीकृतेन धनुषाधिगता च कृष्णा यत्सन्निधावहमुखाण्डवमग्नये दामिन्द्रं च सामरगणं तरसा विजित्य लब्धा सभामयकृताद्भुतशिल्पमाया दिग्भ्यो हरन् नृपतयो बलिमध्वरेते यत्सन्निधौ नृपशिरोङ्घ्रिमहन्मखार्थ आर्योऽनुजस्तव गदायुधसत्त्ववीर्यः तेनाहृताः प्रमथनाथमखाय भूपा यन्मोचिताभ्युदनयन् बलिमध्वरेते पत्न्यास्तवापि मखकृप्तमहाभिषेकश्लाघिष्ठचारुकबरं कितवैः सभायाम् स्पृष्टं विकीर्य पदयोः पतिताश्रुमुख्यो यैस्तत्स्त्रियोऽन्यकृत तत्स विमुक्तकेश्यः यत्तेजसाथ भगवान् युधिशूलपाणिर्विस्मापितः स गिरिशोऽस्त्रमदान्निजं मे अन्येऽपि चाहममुनैव कलेवरेण प्राप्तो महेन्द्रभवने महदासनार्धम् तत्रैव मे विहरतो भुजदण्डयुग्मं गाण्डीवलक्षणमरातिवधाय देवाः सेन्द्राश्रिता यदनुभावितमाजमीढतेनाहमद्य मुषितः पुरुषेण भूम्ना यद्बान्धवः कुरुबलाब्धिमनन्तपारमेको रथेन तरसा तरमार्यसत्त्वः प्रत्याहृतं पुरुधनं च मया परेषां तेजः परं मणिमयं च हृतं शिरोभ्यः यो भीष्मकर्णगुरुशल्य च मूष्वदभ्रराजन्यवर्यरथमण्डलमण्डितासु अग्रे चरो मम रथे रथयूथपानामायुर्मनांसि च दृशा सहसा यदार्च्छत् यद्दोषु मां प्रणिहितं गुरुभीष्मकर्णद्रौणित्रिगर्तशलसैन्धवबाह्लिकाद्यैः अस्त्राण्यमेयमहिमानि निरूपितानि नोपस्पृशुर्नृहरिदासमिवासुराणि यन्मे नृपेन्द्र तदतर्क्यविहार ईशो यो लब्धरूपमवदद्रणमूर्ध्निदर्शी यन्मायया वृतदृशो न विदुः परन्तं सूत्रादयोऽहमहमस्मि ममेति भव्याः सौत्ये वृतः कुमतिनात्मद ईश्वरो मे यत्पादपद्ममभवाय भजन्ति भव्याः संश्रान्तवाहमरयो रथिनो भुविष्ठन्न प्राहरन्यदनुभावनिरस्तचित्ताः नर्माण्युदाररुचिरस्मितशोभनानि हे पार्थ हेऽर्जुनसखे कुरु नन्दनेति सञ्जल्पितानि नरदेवहृदि स्पृशानि स्मर्तुर्लुठन्ति हृदयं मम माधवस्य शय्यासनाटनविकत्थनभोजनादिष्वैक्याद्वयस्य ऋभुमानिति विप्रलब्धः
सख्युः सखेव पितृवत्तनयस्य सर्वं सेहे महामहितया कुमते रघं मे सोऽहं नृपेन्द्ररहितः पुरुषोत्तमेन सख्या प्रियेण सुहृदा हृदयेन शून्यः अध्वन्युरुक्रमपरिग्रहमङ्गरक्षन् गोपैरसद्भिरबलेव विनिर्जितोऽस्मि तद्वै धनुस्त इषवः सरथो हयास्ते सोऽहं रथी नृपतयो यत आमनन्ति सर्वं क्षणेन तदभूदसदीशरिक्तं भस्मन्हुतं कुहकराद्धमिवोक्तमूषे राजंस्त्वयाभिपृष्टानां सुहृदान्नः सुहृत्पुरे विप्रशापविमूढानान्निघ्नतां मुष्टिभिर्मिथः वारुणीं मदिरां पीत्वा मदोन्मथितचेतसाम् अजानतामिवात्मानं चतुःपञ्चावशेषिताः प्रायेणैतद्भगवत ईश्वरस्य विचेष्टितं मिथो निघ्नन्ति भूतानि भावयन्ति च यन्मिथः जलौकसाञ्जले यद्वन्महान्तोदन्त्यणीयसः दुर्बलान् बलिनो राजन्महान्तो बलिनो मिथः एवं बलिष्ठैर्यदुभिर्महद्भिरितरान् विभुः यदून्यदुभिरन्योन्यं भूभारं सञ्जहारः कण्टकं कण्टकेनैव द्वयं चापीशितुः समम् देशकालार्थयुक्तानि हृत्तापोपशमानि च हरन्ति स्मरतश्चित्तं गोविन्दाभिहितानि मे सूत उवाच एवं चिन्तयतो जिष्णोः कृष्णपादसरोरुहम् सौहार्देनातिगाढेन शान्तासीद्विमला मतिः सूत उवाच वासुदेवाङ्घ्र्यभिध्यानपरिबृंहितरं हसा भक्त्या निर्मथिताशेषकषायधिषणोऽर्जुनः गीतं भगवता ज्ञानं यत्तत्सङ्ग्राममूर्धनि कालकर्मतमोरुद्धं पुनरध्यगमद्विभुः विशोको ब्रह्मसम्पत्त्या सञ्छिन्नद्वैतसंशयः लीनप्रकृतिनैर्गुण्यादलिङ्गत्वादसम्भवः निशम्य भगवन्मार्गं संस्थां यदुकुलस्य च स्वः पथाय मतिञ्चक्रे निवृत्तात्मा युधिष्ठिरः यदा मुकुन्दो भगवानिमां महीञ्जहौ स्वतन्वा श्रवणीयसत्कथः तदा हरावप्रतिबुद्धचेतसामभद्रहेतुः कलिरन्ववर्तत युधिष्ठिरस्तत्परिसर्पणं बुधः पुरे च राष्ट्रे च गृहे तथात्मनि विभाव्यलोभानृतजिह्महिंसनाद्य धर्मचक्रं गमनाय पर्यधात् स्वराट् पौत्रं विनीतं तमात्मनो नवमङ्गुणैः तोयनीव्याः पतिं भूमेरभ्यषिञ्चद्गजाह्वये मधुरायां ततो वज्रं शूरसेनपतिं ततः प्राजापत्यान्निरूप्येष्टिमग्नीन पिबदीश्वरः विसृज्य तत्र तत्सर्वं दुकूलवलयादिकं निर्ममो निरहङ्कारः सञ्छिन्नाशेषबन्धनः वाचञ्जुहाव मनसि तत्प्राण इतरे परम् धृत्या ह्यपानं सोत्सर्गं तत्परत्वे ह्यजोहवीत् त्रित्वे हुत्वाथ पञ्चत्वं तच्चैकत्वे जुहोन्मुनिः सर्वमात्मन्यजुहवीद्ब्रह्मण्यात्मानमव्यये चीरवासा निराहारो बद्धवाङ्मुक्तमूर्धजः दर्शयन्नात्मनो रूपं जडोन्मत्तपिशाचवत् अनपेक्षमाणो निरगाद् अशृण्वन् बधिरो यथा उदीचीं प्रविवेशाशाङ्गतपूर्वां महात्मभिः हृदि ब्रह्मपरं ध्यायन्नावर्तेत गतो यतः सर्वे तमनुनिर्जग्मुर्भ्रातरः कृतनिश्चयाः कलिना धर्ममिश्रेण दृष्ट्वा स्पृष्टाः प्रजा भुवि ते साधुकृतसर्वार्था ज्ञात्वात्यन्तिकमात्मनः मनसा धारयामासुरवैकुण्ठचरणाम्बुजम् तद्ध्यानोद्रिक्तया भक्त्या विशुद्धधिषणाः परे तस्मिन्नारायणपद एकान्तमतयोपतन्
अवापुर्दुरवापन्त असद्भिर्विषयात्मभिः विधूतकल्मषस्थानं विरजेनात्मनैव हि द्रौपदी च तदाज्ञाय पतीनामनपेक्षताम् वासुदेवे भगवति एकान्तमतिरापतत् यः श्रद्धयैतद्भगवत्प्रयाणं पाण्डोः सुतानामपि सम्प्रयाणम् शृणोत्यलं स्वस्त्ययनं पवित्रं लब्ध्वा हरौ भक्तिमुपैति शान्तिम् सूत उवाच ततः परीक्षद्विजवर्यशिक्षया महीं महाभागवतस्य शासः यथा हि सूत्यामभिजातकोविदाः समादिशन् विप्रमहद्गुणांस्तथा स उत्तरस्य तनयामुपयेम इरावतीम् जनमेजयादींश्चतुरस्तस्यामुत्पादयत्सुतान् आजहाराश्वमेधां स्त्रीन् गङ्गायां भूरि दक्षिणान् शारद्वतं गुरुं कृत्वा देवा यत्राक्षिगोचराः निजग्राहौजसा धीरः कलिन्दिग्विजये क्वचित् नृपलिङ्गधरं शूद्रं घन्तं गोमिथुनं पदा शौनक उवाच कस्य हेतोर्निजग्राहकलिन्दिग्विजये नृपः नृदेवचिह्नधृक्शूद्रः कोऽसौ गां यः पदाहनत् तत्कथ्यतां महाभाग यदि विष्णुकथाश्रयम् अथवास्य पदाम्भोजमकरन्दलिहां सताम् किमन्यैरसदालापैरायुषो यदसद्व्ययः क्षुद्रायुषान् नृणामङ्गमर्त्यानां मृतिमृच्छताम् इहोपहूतो भगवान् मृत्युश्यामित्रकर्मणि न कश्चिन्म्रियते तावद्यावादास्त इहान्तकः एतदर्थं हि भगवानाहूतः परमर्षिभिः अहो नृलोके पीयेत हरिलीलामृतं वचः मन्दस्य मन्दप्रज्ञस्य प्रायो मन्दायुषश्च वै निद्रया ह्रियते नक्तं दिवा चाप्यर्थकर्मभिः सूत उवाच यदा परीक्षित्कुरुजाङ्गले वसन् कलिं प्रविष्टन् निजचक्रवर्तिते निशम्य वार्तामनतिप्रियान् ततः शरासनं संयुगरोचिराददे स्वलङ्कृतं श्यामतुरङ्गयोजितं रथं मृगेन्द्रध्वजमास्थितः पुरात् वृतो रथाश्वद्विपपत्तियुक्तया स्वसेनया दिग्विजयाय निर्गतः भद्राश्वं केतुमालं च भारतं चोत्तरान् कुरून् किं पुरुषादीनि सर्वाणि विजित्य जगृहे बलिम् तत्र तत्रोपशृण्वानः स्वपूर्वेषां महात्मनां प्रगीयमानं पुरतः कृष्णमाहात्म्यसूचनम् आत्मानं च परित्रातमश्वत्थाम्नोऽस्त्रतेजसः स्नेहं च वृष्णिपार्थानां तेषां भक्तिं च केशवे तेभ्यः परमसन्तुष्टः प्रीत्युजृम्भितलोचनः महाधनानि वासांसि ददौ हारान्महामनाः सारथ्यपार्षदसेवनसख्यदौत्यवीरासनानुगमनस्तवनप्रणामैः स्निग्धेषु पाण्डुषु जगत्प्रणतस्य विष्णोः भक्तिं करोति नृपतिश्चरणारविन्दे तस्यैवं वर्तमानस्य पूर्वेषां वृत्तमन्वहम् नातिदूरे किलाश्चर्यं यदासीत्तन्निबोध मे धर्मः पदैकेन चरन्विच्छायामुपलभ्य गाम् पृच्छति स्माश्रुवदनां विवत्सामिव मातरम् धर्म उवाच कच्चिद्भद्रे नामयमात्मनस्ते विच्छायासिम्लायता यन्मुखेन आलक्षये भवतीमन्तराधिन्दूरे बन्धुं कञ्चन शोचसीव पादैर्न्यूनं शोचसि मैकपादमुतात्मानं वृषलैर्भोक्ष्यमाणम् अथोऽसुरादीन् हृतयज्ञभागान् प्रजा उतस्मिन्मघवत्यवर्षति अरक्षमाणा स्त्रिय उर्विबालाञ्छोचस्यथो पुरुषादैरिवार्तान् वाचन् देवीं ब्रह्मकुले कुकर्मण्यब्रह्मण्ये राजकुले कुलाग्र्याम् किंक्षत्रबन्धून् कलिनोपसृष्टान् राष्ट्राणि वा तैरवरोपितानि
इतस्ततो वाशनपानवासस्नानव्यवायोत्सुकजीवलोकम् यद्वाथ ते भूरिभारावतारकृतावतारस्य हरेर्धरित्री अन्तर्हितस्य स्मरति विसृष्टा कर्माणि निर्वाणविलम्बितानि इदं ममाचक्ष्वतवाधिमूलं वसुन्धरे येन विकर्षितासि कालेन वाते बलिना वलीढं सुरार्चितं किं प्रभुनाद्य सौभगम् धरोवाच भवान् हि वेद तत्सर्वं यन्मान् धर्मानुपृच्छसि चतुर्भिः वर्तसे येन पादैर्लोकसुखावहैः सत्यं शौचं दया दानं त्यागः सन्तोष आर्जवम् शमोदमः तपः साम्यं तितिक्षोपरतिः श्रुतम् ज्ञानं विरक्तिरैश्वर्यं शौर्यं तेजो धृतिः स्मृतिः स्वातन्त्र्यं कौशलं कान्तिः सौभगं मार्दवं क्षमा प्रागल्भ्यं प्रश्रयशीलं सह ओजो बलं भगः गाम्भीर्यं स्थैर्यमास्तिक्यं कीर्तिर्मानोऽनहङ्कृतिः इमे चान्ये च भगवन्नित्या यत्र महागुणाः प्रार्थ्या महत्त्वमिच्छद्भिः न च यान्ति स्म कर्हिचित् तेनाहं गुणपात्रेण श्रीनिवासेन साम्प्रतम् शोचामि रहितं लोकं पाप्मना कलिनेक्षितम् आत्मानं चानुशोचामि भवन्तं चामरोत्तमा देवान् ऋषीन् पितॄन् साधून् सर्वान् वर्णांस्तथाश्रमान् ब्रह्मादयो बहुतिथं यदपाङ्गमोक्षकामा यथोक्तविधिना भगवत्प्रपन्नाः सा श्रीस्ववासमरविन्दवनं विहाय यत्पादसौभगमलं भजतेऽनुरक्ता तस्याहमब्जकुलिशाङ्कुशकेतुकेतैः श्रीमत्पदैर्भगवतः समलङ्कृताङ्गी त्रीनत्यरोचमुपलब्धतपो विभूतिर्लोकान् समां व्यसृजदुत्स्मयतीं तदन्ते यो वै ममातिभरमासुरवंशराज्ञामक्षौहिणीशतमपानुददात्मतन्त्रः त्वां दुःस्थमूनपदमात्मनि पौरुषेण सम्पादयन्यदुषु रम्यमबिभ्रदङ्गम् का वा सहेतविरहं पुरुषोत्तमस्य प्रेमावलोकरुचिरस्मितवल्गुजल्पैः स्थैर्यं समानमहरन्मधुमानिनीनां रोमोत्सवो मम यदङ्घ्रिविटङ्कितायाः सूत उवाच तयोरेवं कथयतोः पृथिवी धर्मयोस्तदा परीक्षिन्नाम राजर्षिः प्राप्तः प्राचीं सरस्वतीम् सूत उवाच तत्र गोमिथुनं राजा हन्यमानमनाथवत् दण्डहस्तं च वृषलं ददृशे नृपलाञ्छनम् वृषं मृणालधवलं मे हन्तमिव बिभ्यतम् वेपमानं पदैकेन सीदन्तं शूद्रपीडितम् गाञ्च धर्मदुघान् दीनां भृशं शूद्रपदाहताम् विवत्सामश्रुवदनां कृशां यवसमिच्छतीम् पप्रच्छरथमारूढः कार्तस्वरपरिच्छदम् मेघगम्भीरया वाचा समारोपितकार्मुकः कस्त्वं मच्छरणे लोके बलाद्धंस्य बलौ बली नरदेवोऽसि वेषेण नटवत्कर्मणा द्विजः सत्वं कृष्णे गते दूरं सह गाण्डीवधन्वना शोच्योऽस्य शोच्यान् रहसि प्रहरन् वधमर्हसि त्वं वा मृणालधवलः पादैर्न्यूनः पदाचरन् वृषरूपेण किं कश्चिद्देवो नः परिखेदयन् न जातु कौरवेन्द्राणां दोर्दण्डपरिरम्भिते भूतले निपतन्त्यस्मिन् विना त्वां प्राणिनां शुचः मा सौरभेयानुशुचो व्येतु ते वृषलाद्भयम् मारोदीरम्बभद्रन्ते खलानां महिषास्तरी यस्य राष्ट्रे प्रजामातर्हिंस्यन्ते साध्वसाधुभिः तस्य मत्तस्य नश्यन्ति कीर्तिरायुर्भगो गतिः एष राज्ञः परो धर्मो ह्यार्तानामार्तिनिग्रहः अतयेनं वधिष्यामि भूतद्रुहमसत्तमम्
को वृश्चत्तव पादां स्त्रीन् सौरभेय चतुष्पदः मा भूवं स्वादृशा राष्ट्रे राज्ञां कृष्णानुवर्तिनाम् आख्याहि वृषभद्रं वस्साधूनामकृतागसाम् आत्मवैरूप्यकर्तारं पार्थानां कीर्तिदूषणम् गलेनागस्य घं युञ्जन् सर्वतोऽस्य च तद्भयम् अनागस्विह भूतेषु य आगस्कृन्निरङ्कुशः आहर्तास्मि भुजं साक्षादमर्त्यस्यापि साङ्गदम् राज्ञो हि परमो धर्मस्वधर्मस्यानुपालनम् शासतोऽन्यान्यथा शास्त्रमनापद्युत्पथानिह धर्म उवाच एतद्वः पाण्डवेयानां युक्तमार्ता भयं वचः येषां गुणगणैः कृष्णो दौत्यादौ भगवान् वृतः न वयं क्लेशबीजानि यतः स्युः पुरुषर्षभ पुरुषन्तं विजानीमः वाक्यभेदविमोहिताः केचिद्वैकल्पवचस आहुरात्मानमात्मनः दैवमन्ये परे कर्म स्वभावमपरे प्रभुम् अप्रतर्क्यादनिर्देश्यादिति केष्वपि निश्चयः अत्रानुरूपं राजर्षे विमृशस्व मनीषया एवं धर्मे प्रवदति स सम्राड्द्विजसत्तमा समाहितेन मनसा विदित्वा प्रत्यचष्टतम् राजोवाच धर्मं ब्रवीषि धर्मज्ञधर्मोऽसि वृषरूपधृक् यदधर्मकृतस्थानं सूचकस्यापि तद्भवेत् अथवा देवमायाया नूनं गतिरगोचरा चेतसो वचसश्चापि भूतानामिति निश्चयः तपः शौचं दया सत्यम् इति पादाः कृते कृताः अधर्माङ्गैस्त्रयो भग्नाः स्मयसङ्गमदैस्तव इदानीं धर्मपादस्ते सत्यं निर्वर्तसे यतः तञ्जिघृक्षत्यधर्मो यमनृतेनैधितः कलिः इयं च भूर्भगवतान्यासितोरुभरा सती श्रीमद्भिस्तत्पदन्यासैः सर्वतः कृतकौतुका शोचन्त्यश्रुकला साध्वी दुर्भगे वोज्झिताधुना अब्रह्मण्या नृपव्याजाः शूद्रा भोक्ष्यन्ति मामिति सूत उवाच इति धर्मं महीं चैव सान्त्वयित्वा महारथः निशातमाददे खड्गं कलये धर्महेतवे तज्जिघां सुमभिप्रेत्य विहाय नृपलाच्छनम् तत्पादमूलं शिरसा समगाद्भयविह्वलः पतितं पादयोर्वीरः कृपया दीनवत्सलः शरण्यो नावधिच्छ्लोक्य आह चेदं हसन्निव राजोवाच न ते गुडाकेशयशोधराणां बद्धाञ्जलेर्भो भयमस्ति किञ्चित् न वर्तितव्यं भवता कथञ्चित् क्षेत्रे मदीये त्वमधर्मबन्धुः त्वां वर्तमानं नरदेवदेहेष्वनुप्रवृत्तोऽयमधर्मयूथः लोभो नृतं चौर्यमनार्यमंहो ज्येष्ठा च माया कलहश्च दम्भः न वर्तितव्यं तदधर्मबन्धो धर्मेण सत्येन च वर्तितव्ये ब्रह्मावर्ते यत्र यजन्ति यज्ञै यज्ञेश्वरं ब्रह्मवितानयज्ञाः यस्मिन् हरिर्भगवानिज्यमान इष्टात्ममूर्तिर्यजतां शन्तनोति कामानमोघान् स्थिरजङ्गमानामन्तर्बहिर्वायुरिवेश आत्मा परीक्षितैव मादिष्टः सकलिर्जातवेपथुः तमुद्यतासि माहेदं दण्डपाणिमिवोद्यतम् यत्र क्व वाथ वत्स्यामि सार्वभौमतवाज्ञया लक्ष्ये तत्र तत्रापि त्वामात्तेषु शरासनम् तन्मे धर्मभृतां श्रेष्ठस्थानं निर्देष्टुमर्हसि यत्रैव नियतो वत्स्य आतिष्ठंस्तेऽनुशासनम् सूत उवाच अभ्यर्थितस्तदा तस्मै स्थानानि कलये ददौ द्यूतं पानं स्त्रियः सूना यत्राधर्मश्चतुर्विधः
पुनश्च याचमानाय जातरूपमदात् प्रभुः ततो नृतं मदः कामो रजो वैरञ्च पञ्चमम् अमूनि पञ्चस्थानानि ह्यधर्मप्रभवः कलिः औत्तरेयेण दत्तानिन्यवसत्तन्निदेशकृत् अथैतानि न सेवेत बुभूषुः पुरुषः क्वचित् विशेषतो धर्मशीलो राजा लोकपतिर्गुरुः वृषस्य नष्टां स्त्रीन् पादांस्तपः शौचन्दयामिति प्रतिसन्दध आश्वास्य महीञ्च समवर्धयत् स एष एतर्ह्यध्यास्त आसनं पार्थिवोचितम् पितामहेनोपन्यस्तं राज्ञारण्यं विविक्षता आस्तेऽधुना स राजर्षिः कौरवेन्द्रः श्रियोल्लसन् गजाह्वये महाभागश्चक्रवर्ती बृहच्छ्रवाः इत्थं भूतानुभावो यमभिमन्युसुतो नृपः यस्य पालयतः क्षोणीं यूयं सत्राय दीक्षिताः सूत उवाच यौ वै द्रौण्यस्त्रविप्लुष्टो न मातुरुदरे मृतः अनुग्रहाद्भगवतः कृष्णस्याद्भुतकर्मणः ब्रह्मशापोत्थिताद्यस्तु तक्षकात् प्राणविप्लवे न सम्मुमोहोरुभयाद्भगवत्यर्पिताशयः उत्सृज्य सर्वतः सङ्गं विज्ञानार्जितसंस्थितिः वैयासकेर्जहौ शिष्यो गङ्गायां स्वकलेवरम् नोत्तमश्लोकवार्तानाञ्जुषतान् तत्कथामृतम् स्यात्सम्भ्रमोऽन्तकालेऽपि स्मरतान् तत्पदाम्बुजम् तावत्कलिर्न प्रभवेत् प्रविष्टोऽपीह सर्वतः यावदीशो महानुर्व्यामाभिमन्यव एकराट् यस्मिन्नह नियर्ह्येव भगवानुत्ससर्जगाम् तदैवेहानुवृत्तो सावधर्मप्रभवः कलिः नानुद्वेष्टि कलिं सम्राट् सारङ्ग इव सारभुक् कुशलान्याशु सिद्ध्यन्ति नेतराणि कृतानि यत् किन्तु बालेषु शूरेण कलिना शूरभीरुणा अप्रमत्तः प्रमत्तेषु यो वृको नृषु वर्तते उपवर्णितमेतद्वः पुण्यं पारीक्षितं मया वासुदेवकथोपेतम् आख्यानं यदपृच्छथ या याः कथा भगवतः कथनीयोरुकर्मणः गुणकर्माश्रया पुंभिः सेव्यास्तास्ता बुभूषुभिः ऋषय ऊचुः सूतजीवसमाः सौम्य शाश्वतीर्विशदं यशः यस्त्वं शंसति कृष्णस्य मर्त्यानाममृतं हिनः कर्मण्यस्मिन्ननाश्वास्ये धूमधूम्रात्मनां भवान् आपाययति गोविन्दपादपद्मासवं मधु तुलयामलवेनापि न स्वर्गन्ना पुनर्भवम् भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिषः को नाम तृप्येद्रसवित्कथायां महत्तमैकान्तपरायणस्य नान्तं गुणानामगुणस्य जग्मुर्योगेश्वराये भवपाद्ममुख्याः ततो भवान् वै भगवत्प्रधानो महत्तमैकान्तपरायणस्य हरेरुदारं चरितं विशुद्धं शुश्रूषतान्नो वितनोतु विद्वन् तन्नः परं पुण्यमसंवृतार्थमाख्यानमत्यद्भुतयोगनिष्ठम् आख्याह्यनन्ताचरितोपपन्नं पारीक्षितं भागवताभिरामम् स वै महाभागवतः परीक्षित्येनापवर्गाख्यमदभ्रबुद्धिः ज्ञानेन वैयासकिशब्दितेन भेजे खगेन्द्रध्वजपादमूलम् सूत उवाच अहो वयं जन्मभृतो महात्मन् वृद्धानुवृत्त्यापि विलोमजाताः दौष्कुल्यमाधिं विधुनोति शीघ्रं महत्तमानामभिधानयोगः कुतः पुनर्गुणतो नाम तस्य महत्तमैकान्तपरायणस्य योऽनन्तशक्तिर्भगवानन्तो महद्गुणत्वाद्यमनन्तमाहुः एतावतालन्ननुसूचितेन गुणैरसाम्येनतिशायनेस्य
इत्वेतरान् प्रार्थयतो विभूतिर्यस्याङ्घ्रिरेणुञ्जुषते न भीप्सोः अथापि यत्पादनखावसृष्टं जगद्विरिञ्चोपहृतार्हणाम्भः शेषं पुनात्यन्यतमो मुकुन्दात्को नाम लोके भगवत्पदार्थः यत्रानुरक्ताः सहसैव धीरा व्यपोह्य देहादिषु सङ्गमूढम् व्रजन्ति तत्पारमहंस्य सत्यं यस्मिन्न हिंसो परमश्च धर्मः अहं हि पृष्टोऽस्य गुणान् भवद्भिराचक्ष आत्मावगमोऽत्र यावान् नभः पतन्त्यात्मसमं पतत्रिणस्तथा समं विष्णुगतिं विपश्चितः एकदा धनुरुद्यम्य विचरन् मृगयां वने मृगाननुगतः श्रान्तः क्षुधितस्तृषितो भृशम् जलाशयमचक्षाणः प्रविवेश साश्रमम् ददर्श मुनिमासीनं शान्तं मीलितलोचनम् प्रतिरुद्धेन्द्रियप्राणमनो बुद्धिमुपारतम् स्थानत्रयात् परं प्राप्तं ब्रह्मभूतमविक्रियम् विप्रकीर्णजटाच्छन्नं रौरवेणाजिनेन च विशुष्यत्तालुरुदकं तथा भूतमयाचत अलब्धतृणभूम्यादिरसम्प्राप्तार्घ्यसूनृतः अवज्ञातमिवात्मानं मन्यमानश्चुकोपः अभूतपूर्वः सहसा क्षुत्रुभ्यामर्दितात्मनः ब्राह्मणं प्रत्यभूद्ब्रह्मन्मत्सरो मन्युरेव च स तु ब्रह्मऋषेरंसे गतासु मुरगं मृषा विनिर्गच्छन् धनुष्कोट्या निधाय पुरमागमत् एष किन्निभृताशेषकर्णो मीलिते क्षणः मुधा समाधिराहोस्वित् किन्न स्यात् क्षत्रबन्धुभिः तस्य पुत्रोऽति तेजस्वी विहरन् बालकोर्भकैः राज्ञाघं प्रापितं तातं श्रुत्वा तत्रेदमब्रवीत् अहो अधर्मः पालानां पृथ्व्या बलिभुजामिव स्वामिन्यघं यद्दासानां द्वारपानां शुनामिव ब्राह्मणैः क्षत्रबन्धुर्हि द्वारपालो निरूपितः स कथं तद्गृहे द्वास्थः स भाण्डं भोक्तुमर्हसि कृष्णे गते भगवति शास्तर्युत्पथगामिनां तान् भिन्नसेतो नद्याहं शास्मि पश्यत मे बलम् इत्युक्त्वा रोषतां राक्षो वयस्यान् ऋषिबालकान् कौशिक्यप उपस्पृश्य वाग्वज्रं विससर्जः इतो लङ्घितमर्यादं तक्षकः सप्तमे हनी धक्ष्यति स्म कुलाङ्गारं चोदितो मे पितृद्रुहम् ततोऽभ्येत्याश्रमं बालो गले सर्पकलेवरम् पितरं वीक्ष्य दुःखार्तो मुक्तकण्ठोरुरोदः स वा आङ्गिरसो ब्रह्मन् श्रुत्वा सुतविलापितम् उन्मील्य शनकैर्नेत्रे दृष्ट्वा चांसे मृतोरगम् विसृज्य पुत्रं पप्रच्छ वत्स कस्माद्विरोदिषि केन वा ते विप्रकृतमित्युक्तः सन्न्यवेदयत् निशम्य शप्तमतदर्हन्नरेन्द्रं सब्राह्मणो नात्मजमभ्यनन्दत् अहो बतां हो महदज्ञते कृतमल्पीयसि द्रोह उरुश्रमो धृतः न वै नृभिर्नरदेवोपराध्यस्तं शप्तुमर्हस्य विपक्वबुद्धे यत्तेजसा दुर्विषहेण गुप्ता विन्दन्ति भद्राण्यकुतो भयाः प्रजाः अरक्ष्यमाणे नरदेवनां निरथाङ्गपाणा वयमङ्गलोकः तदा हि चोरप्रचुरो विनङ्क्षत्यरक्ष्यमाणो विवरूथवत्क्षणात् तदद्यनः पापमुपैत्यनन्वयं यन्नष्टनाथस्य पशोर्विलुम्पकाः परस्परं घ्नन्ति शपन्ति वृञ्जते पशून् स्त्रियोऽर्थान् पुरुदस्य वो जनाः तदार्यधर्मश्च विलीयते नृणां वर्णाश्रमाचारयुतस्त्रयीमयः ततोऽर्थकामाभिनिवेशितात्मनां शुनाङ्कपीनामिव वर्णसङ्करः धर्मपालो नरपतिः स तु सम्राट् बृहच्छ्रवाः साक्षान्महाभागवतो राजर्षिर्हयमेधयाट्
क्षुत्रच्छ्रमान्वितो दीनो नैवास्मच्छापमर्हति अपापेषु स्वभृत्येषु बालेनापक्वबुद्धिना पापं कृतं तद्भगवान् सर्वात्मा क्षन्तुमर्हति तिरस्कृता विप्रलब्धाः शप्ताः क्षिप्ता हता अपि नास्य तत्प्रतिकुर्वन्ति तद्भक्ताः प्रभवोऽपि हि इति पुत्रकृताघेन सोऽनुतप्तो महामुनिः स्वयं विप्रकृतो राज्ञा नैवाघं तदचिन्तयत् साधवः प्रायशो लोके परैर्द्वन्द्वेषु योजिताः न व्यथन्ति न हृष्यन्ति यत आत्मा गुणाश्रयः। सूत उवाच महीपतिस्त्वथ तत्कर्मगर्ह्यं विचिन्तयन्नात्मकृतं सुदुर्मनाः अहो मया नीचमनार्यवत्कृतं निरागसि ब्रह्मणि गूढतेजसि ध्रुवं ततो मे कृतदेवहेलनाद्दुरत्ययं व्यसनन्नातिदीर्घात् तदस्तु काममघनिष्कृताय मे यथा न कुर्यां पुनरेवमद्धा अद्यैव राज्यं बलमृद्धकोशं प्रकोपितब्रह्मकुलानलो मे दहत्वभद्रस्य पुनर्न मे भूत्पापीयसी धीर्द्विजदेवतासु सचिन्तयन्नित्थमथा शृणोद्यथा मुनेः सुतोक्तान्निकृतिं तक्षकाख्यात् ससाधु मेनेन चिरेण तक्षकादलं प्रसक्तस्य विरक्तिकारणम् थो विहाये मम मुञ्चलोकं विमृश्यतौ हेयतया पुरस्तात् कृष्णाङ्घ्रिसेवामभिमन्यमान उपाविशत्प्रायममर्त्यनद्याम् या वैलसच्छ्रीतुलसी विमिश्रकृष्णाङ्घ्रिरेण्वभ्यधिकाम्बुनेत्री पुनात्यशेषानुभयत्र लोकान् कस्तान्न सेवेतमरिष्यमाणः इति व्यवस्थाय च पाण्डवेयः प्रायोपवेशं प्रतिविष्णुपद्याम् दध्यौ मुकुन्दाङ्घ्रिमनन्यभावो मुनिव्रतो मुक्तसमस्तसङ्गः तत्रोपजग्मुर्भुवनं पुनाना महानुभावा मुनयः सशिष्याः प्रायेण तीर्थाधिगमापदेशैः स्वयं हि तीर्थानि पुनन्ति सन्तः अत्रिर्वसिष्ठश्च वनः शरद्वान् अरिष्टनेमिर्भृगुरङ्गिराश्च पराशरोगाधिसुतोऽथ राम उचथ्य इन्द्रप्रमतीध्मवाहौ मेधातिथिर्देवल आर्ष्टिषेणो भरद्वाजो गौतमः पिप्पलादः मैत्रेय उर्वः कवयः कुम्भयोनिः द्वैपायनो भगवान्नारदश्च अन्ये च देवर्षिब्रह्मर्षिवर्या राजर्षिवर्या अरुणादयश्च नानार्षेयप्रवरान् समेतान् अभ्यर्च्य राजा शिरसा ववन्दे सुखोपविष्टेष्वथ तेषु भूयः कृतप्रणामः स्वचिकीर्षितं यत् विज्ञापयामास विविक्तचेता उपस्थितोऽग्रेऽर्घ्यगृहीतपाणिः राजोवाच अहो वयं धन्यतमा नृपाणां महत्तमानुग्रहणीयशीलाः राज्ञाङ्कुलं ब्राह्मणपादशौचमाराद्विसृष्टं बतगर्ह्यकर्म तस्यैव मेस्त्वद्य परावरेशे व्यासक्तचित्तस्य गृहेष्वभीक्ष्णम् निर्वेदमूलो द्विजशापरूपो यत्र प्रसक्तो भयमेव धत्ते तम्मोपविष्टं प्रतियान्तु विप्रा गङ्गा च देवी धृतचित्तमीशे द्विजोपसृष्टः कुहकस्तक्षको वादशत्वलङ्गायत विष्णुगाथाः पुनश्च भूयाद्भगवत्यनन्ते रतिः प्रसङ्गश्च तदाश्रयेषु महत्सु यां व्याम् उपयामि सृष्टिं मैत्रियस्तु सर्वत्र नमो द्विजेभ्यः इति स्म राजा व्यवसाययुक्तः प्राचीनकाग्रेषु कुशेषु धीरः उदम्मुखो दक्षिणकूल आस्ते समुद्रपत्न्या स्वसुतेऽन्यस्तभारः विहाय सर्वं नरदेवचिह्नं केयूरहाराङ्गदमौलिरत्नान् रत्नाङ्गुलीयान् विमलान् निरस्य पवित्रपाणिर्मुनिवेशास्ते एवञ्च तस्मिन्नरदेवदेवे प्रायोपविष्टे दिवि देवसङ्घाः प्रशस्य भूमौ व्यकिरन् प्रसूनैर्मुदा मुहुर्दुन्दुभयश्च नेदुः
महर्षयो वै समुपागता ये प्रशस्य साध्वित्यनुमोदमानाः ऊचुः प्रजानुग्रहशीलसारा यदुत्तमश्लोकगुणानुरूपम् न वा इदं राजर्षिवर्यचित्रं भवत्सु कृष्णं समनुव्रतेषु येध्यासनं राजकिरीटजुष्टं सद्यो जहुर्भगवत्पार्श्वकामाः सर्वे वयं तावदिहास्महेऽथ कलेवरं यावदसौ विहाय अजं परं विरजस्कं विशोकं यास्यत्ययं भागवतप्रधानः। सूत उवाच आश्रुत्य तदृशिगणवचः परीक्षित्समं मधुश्च्युद्गुरुशापव्यलीकम् आभाषतैनानभिवन्द्ययुक्तः शुश्रूषमाणश्चरितानि विष्णोः। राजोवाच समागताः सर्वत एव सर्वे वेदा यथा मूर्तिधरास्त्रिपृष्ठे नेहाथवा मुत्र च कश्चनार्थरुते परानुग्रहमात्मशीलाः। ततश्च वः प्रश्नमिमं विपृच्छे विश्रभ्य विप्रा इति कृत्यतायाम् सर्वात्मनां म्रियमाणैस्तु कृत्यं शुद्धं च तत्रामृषताभियुक्ताः। सूत उवाच तत्राभवद्भगवान् व्यासपुत्रो यदृच्छया गामटमानोऽनपेक्षः अलक्ष्यलिङ्गो निजलाभतुष्टो वृतश्च बालैरवधूतवेषः तन्द्व्यष्टवर्षं सुकुमारपादकरोरुबाह्वं सकपोलगात्रम् चार्वारुणाक्षोन्नसतुल्यकर्णं शुभ्राननङ्कं बुसुजातकण्ठम् निगूढचत्रुं पृथुतुङ्गवक्षसम् आवर्तनाभिं वलिवल्गूदरं च दिगम्बरं वक्रविकीर्णकेशं प्रलम्बबाहुं स्वमरोत्तमाभम् श्यामं सदा पीच्यवयोऽङ्गलक्ष्म्या स्त्रीणां मनोज्ञं रुचिरस्मितेन प्रत्युत्थिता मुनयश्चासनेभ्यस्तल्लक्षणज्ञा अपि गूढवर्चसम् स विष्णुरातोतिथय आगताय तस्मै सपर्यां शिरसा जहार ततो निवृत्ता ह्यबुधा स्त्रियोर्भकामहासने चोपविवेशपूजितः ससंवृतस्तत्र महान्महीयसां ब्रह्मर्षिराजर्षिदेवर्षिसङ्घैः व्यरोचतालं भगवान् यथेन्दुर्ग्रहर्क्षतारानिकरैः परीतः प्रशान्तमासीनमकुण्ठमेधसं मुनिन्नृपो भागवतोऽभ्युपेत्य प्रणम्य मूर्ध्ना वहितः कृताञ्जलिर्नत्वा गिरा सूनृतयान्वपृच्छत्। राजोवाच अहो अद्य वयं ब्रह्मन्सत्सेव्याः क्षत्रबन्धवः कृपयातिथिरूपेण भवद्भिस्तीर्थकाः कृताः येषां संस्मरणात् पुंसः सद्यः शुध्यन्ति वै गृहाः किं पुनर्दर्शनस्पर्शपादशौचासनादिभिः सान्निध्यात्ते महायोगिन् पातकानि महान्त्यपि सद्यो नश्यन्ति वै पुंसां विष्णोरिवसुरेतराः अपि मे भगवान् प्रीतः कृष्णः पाण्डुसुतप्रियः पैतृष्वसेयप्रीत्यर्थं तद्गोत्रस्याप्तबान्धवः अन्यथा ते व्यक्तगतेर्दर्शनं नः कथं नृणाम् नितरां म्रियमाणानां संसिद्धस्य वरीयसः अतः पृच्छामि संसिद्धं योगिनां परमं गुरुं पुरुषस्येह यत्कार्यं म्रियमाणस्य सर्वदा यच्छ्रोतव्यमथो जाप्यं यत्कर्तव्यं नृभिः सदा स्मर्तव्यं भजनीयं वा ब्रूहि यद्वा विपर्ययम् नूनं भगवतो ब्रह्मन् गृहेषु गृहमेधिनां न लक्ष्यते ह्यवस्थानमपि गोदोहनं क्वचित्। सूत उवाच एवमाभाषितः पृष्टः स राज्ञा श्लक्ष्णया गिरा प्रत्यभाषत धर्मज्ञो भगवान् बादरायणिः